नमस्कारः। सम्प्रति संस्कृतवार्ताः प्रवाचिक श्रीलेखा। अथ वार्ताः। प्रधानमन्त्री ब्रिटनदेशः। प्रधानमन्त्री श्रीनरेन्द्रमोदी ह्यः ब्रिटनदेशीयेन राज्ञा चार्ल्स् तृतीयेन सह वार्तां कृतवान्। उभयोः देशयोः मध्ये ऐतिहासिकान् सम्बन्धान् संस्मरन्तौ उभौ नेतारौ भारत-ब्रिटनयोः मध्ये राजनैतिकसहभागित्वाय स्वीयप्रतिबद्धतायां पुष्टिं कृतवन्तौ। एकस्मिन् सामाजिकसन्देशपटले प्रधानमन्त्री अलिखत् यत् असौ ऋतुदशाकार्याचरणं स्थिरतां च समेत्य पारस्परिकहितानां विविधेषु विषयेषु चर्चां कृतवान्। लोकसभाध्यक्षः। लोकसभाध्यक्षेण ओम बिडला इत्यनेन कठोरादिष्टं यत् केनापि राजनीतिकदलेन सांसदसमूहैश्च संसद्भवनस्य कस्मिन्नपि द्वारे प्रदर्शयन् नैव आचरणीयम् इति निर्देशोऽयं ह्यः संसत्परिसरे जातां घटनाम् अभिलक्ष्य प्रख्यापितः। यदा काङ्ग्रेस् भाजपा दलयोः सांसदैः विरोधप्रदर्शनकाले पारस्परिकः प्रहारः कृतः, येन हि द्वौ सांसदौ व्रणितौ जातौ, उभौ सांसदौ चिकित्सालये चिकित्सां प्राप्तवन्तौ च। दिल्ल्यारक्षिः। भाजपेति दलेन ख्यापित परिवेदनान्तरं दिल्ल्यारक्षकैः काङ्ग्रेस् दलस्य राहुलगान्धिनः विरुध्य प्राथमिकी पञ्जीकृता। दिल्ल्यारक्षिणा प्रोदीरितं यत् केवलं भारतीयन्यायसंहितायाः 9अधिकैकशतं धारा अपसारिता, अन्याः च सर्वाः धाराः ताः एव सन्ति याः परिवेदनायां प्रदत्ताः। भाजपेति दलस्य अनुरागसिंहठाकुरः, भासुरीस्वराजः, हेमङ्गजोशी इत्यये ह्यः लोकसभायाः विपक्षनेतुः राहुलगान्धिनः विरुध्य संसत्मार्गस्य दिल्ल्यारक्षीस्थानके प्राथमिकीं सूचितवन्तः। अमितशाहः। केन्द्रीयगृहमन्त्री श्री अमितशाहः उक्तवान् यत् प्रधानमन्त्रिणः नरेन्द्रमोदिनः आतङ्कवादं विरुध्य शून्यसहिष्णुतानीत्यानुसारं प्रशासनं शीघ्रमेव जम्मूकश्मीरस्य आतङ्कवादमुक्तं लक्ष्यं प्राप्स्यति इति। तत्रैव एतदर्थं सर्वाणि संसाधनानि समुपलब्धानि कारयिष्यते। ह्यः नवदिल्ल्यां जम्मूकश्मीरस्य स्थितिं समादाय जातस्य एकस्य उच्चस्तरीयसुरक्षोपवेशनस्य अध्यक्षतां कुर्वन् श्री शाह उक्तवान्, मोदीप्रशासनं समेषां सुरक्षाबलानां संयुक्तप्रयासैः जम्मूकश्मीरे आतङ्कवादे पूर्णतया प्रभुत्वस्थापनाय प्रतिबद्धं वर्तते। विधानसभा-लोकसभानिर्वाचनेषु कृता सहभागिता एतत् प्रदर्शयति यत् जम्मूकश्मीरस्य जनाः देशस्य लोकतन्त्रे विश्वसन्ति इति। विदेशसचिवः यात्रा। विदेशसचिवः विक्रममिस्री इत्येषः अद्यारभ्य मॉरिशस् देशस्य 3-दिवसीययात्रार्थं गच्छति इति। इयं यात्रा प्रधानमन्त्रिणः नवीनचन्द्ररामगुलामा इत्यस्य नेतृत्वे मॉरिशस् देशे नवीनप्रशासनस्य निर्माणानन्तरं भारत-मॉरिशस् देशयोर्मध्ये प्रथमम् उच्चस्तरीयं द्विपक्षीयसहभागित्वं वर्तते। अवधेयं वर्तते यत् उभयोः देशयोः मध्ये निहिताः सम्बन्धाः प्राचीनकालादेव विद्यन्ते, याः हि इतिहास-संस्कृति-परम्परासु आधारिताः वर्तन्ते। इयं यात्रा मॉरिशस् देशेन सह भारतस्य द्विपक्षीयसम्बन्धान् इतोपि अग्रे समेधितुम् अवसरत्वेन दृश्यते इति। परीक्षा पे चर्चा इति।
परीक्षा पे चर्चा इत्येतस्य अष्टमं संस्करणम् आगामिनि मासे आयोजयिष्यते। प्रधानमन्त्रिणा नरेन्द्रमोदिना प्रारब्धाय विलक्षणाय संवादात्मकाय कार्यक्रमाय पञ्जीयनकार्यम् उद्घाटितम्, यद्धि मै गव् इत्यस्मिन् आन्तर्जालिके जनवरी मासस्य 14 दिनाङ्कपर्यन्तम् उद्घाटितं भविष्यति। बालानां परीक्षासम्बन्धं मानसिकावसादं दूरीकर्तुम् अयं कार्यक्रमः छात्रेभ्यः अभिभावकेभ्यः शिक्षकेभ्यः च महत्वपूर्णः वर्तते। क्रिकेट् महिलानां 20 प्रति 20 अन्ताराष्ट्रिय क्रिकेट् प्रतिस्पर्धायां ह्यः रात्रौ मुम्बय्याः DV पटेल् क्रीडाङ्गणे प्रतिस्पर्धायाः तृतीया अन्तिमे च द्वन्द्वे भारतीयदलेन वेस्ट्इण्डीस् दलं 2 इत्यङ्कान्तरालेन पराजित्य शृङ्खला स्वनाम्नि पञ्जीकृता इति वार्ताः।